शानो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पूरुखः पादोऽस्य विश्वभूतानि त्रिपादस्य अमृतं दिवे त्रिपादोऽर्ध उदयत्पूरुखः पादोऽसेहा भवत् पुनः ततो विक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपूरुखः स जातो अतिरिचयत पश्चात् भूमि मदो पुरः तस्मात् विज्ञात् सर्वभूतः ऋचः सामान्य जग्निरे छन्दागोषि जग्निरे तस्मात् जदु तस्मात् अजायत तस्मात् अजायन्त जे केचो भयतः गावो अजगिरे तस्मात् जाता अजावयः तं जगं वैकि प्रोक्षन् पुरुकं जातमग्रतः तेन देवा अयजन्त साध्या लिखयश्च जे चत्पुरुखं वयदु कतिदा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः उरुतवश्यचिद्वैगुशूद्रो अजायत श्रोत्राद्वाइश प्राणश मुखाद्विनिरजायत नाभ्या आसीदन्तरिक्षगुंशीर्षोद्यौः समवर्तता पद्भ्यां भूमिदिशः श्रोत्रा तथा लोकान् अकल्पयन् ओम हिरण्यवर्णां हरिणीं सुवर्णं वस्त्रस्यां चन्द्रमाहिर्णीं लक्ष्मीं जातवेदो मावः जातवेदो लक्ष्मीं अन्वगामिनीं यस्याहिरण्यरुण्डेऽहं